चतुर्थः सर्गः लङ्कायां परिभ्रमणम् सनिर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अध्वारेण महाबाहुः प्राकारम् अभिपुप्लुवे प्रविश्य नगरीं लङ्कां कपिराजहितं करः चक्रेतपादं सव्यं च शत्रूणां सतु मूर्धनि प्रविष्ट सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापदमास्थाय मुक्ता पुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्याम् अपि ययो कपिः हसितोत्कृष्टनिनदैः तुर्यघोषपुरःसरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमुख्यै पुरी रम्या बबासे द्यौरिवाम्बुदैः प्रज्ज्वालपुरी लङ्का रक्षो गणगृहे शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता गृहमुख्यै पुरी भूयो बबासे द्यौरिवाम्बुदैः तां चित्रमाल्याभरणां कपिराजहितं राघवार्तां सरन् श्रीमान् ददर्श जननं दच भवनात् भवनं गच्छ ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतं त्रिस्थानस्वरभूषितं श्रीनामदसमृद्धानां दिवि चाप्सरसामिव शुश्राव काञ्चिनिनदं नूपुराणां च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च श्वेलितांश्च ततस्ततः शुश्राव जपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् कोजिनाम्बरवाससः दर्पमुष्टिप्रकरणान् अग्निकुण्डायुतांस्तथा कूटमुद्गरपाणिंश्च दण्डायुधधरानपि एकाक्षाणेककर्णांश्च लम्बोदरपयोधरान् करालान् भुक्नवक्त्रांश्च विकटान् वामनांस्तथा दन्विनः खड्गिनश्चैव शदग्निमुसलायुधान् परिगौतमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घादिह्रस्वकान् अतिगौरान् महाकृष्णान् अतिगुब्जान् अतिवामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः शग्विनस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रम् अव्यग्रम्
आरक्षं मध्यमं कपिः राक्षोऽधिपति निर्दिष्टं ददर्शान्त पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावतंसाभिः परिघाभिः समावृतम् प्राकारावृतमद्यन्तम् ददर्श स महाकपिः त्रिविष्टभनिभं दिव्यं दिव्यनादविनादितम् बाजिहेशितसङ्घुष्टम् आदितं भूषणैस्तदा रथैर्यानैर्विमानश्च तदा अद्भुतहयैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातु दानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश महाकपिः सहेमजाम्बूनदचक्रवाळं महार्घमुग्धामणिभूषितान्तम् परार्घ्यकालागरुचन्दनाक्तं स रावणान्तपुरमाविवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः।